अथ शान्तिसूक्तम्। हरिः ॐ रेचं वाचं प्रपद्ये मनोजजुः प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजौ महिप्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु। शन्नो भवतु भुवनस्य जस्पतिः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। कया नश्चित्र आभुवदूती सदा वृधः सखा कया सतिष्ठया भृता कस्त्वा सत्यो मदानामग्गुहिष्ठो मत्सदन्धसः दृढाचिदारुखे वसु। अभिखुणः सखीनामविता जरितॄणाम् सतं भवास्युतिभिः। कया त्वं न ऊर्त्याभिप्रमन्धसे बृखन कया स्तोस्तृभ्य आभर। इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे सञ्चतुष्पदे। शन्नो मित्रः शं वरुणः शन्नो भवत्यर्जमा। शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। शन्नो वातः पवताग्गुसन्नस्तपतु सूर्यः। शन्नः कनिक्रदेवः पर्जन्यो अभिर्वरेखतु। अहानिशं भवन्तु नः सघोरात्रि प्रतिधीयताम्। शन्न इन्द्राग्नि भवतामवोभिः। शन्न इन्द्रावरुणा रातहव्या। शन्न इन्द्रा पूखणा भाजसातौ। शमिन्द्रा सोमा सुविताय संजोः। शन्नो देवीरभिष्टय आपो भवन्तु पीतये। संजोरविश्रवन्तु नः। स्योना पृथिविनो भवान्द्रक्षरा निवेशनी। जच्छानः सर्मसप्रथाः। आपोष्ठामयो भुवस्तान ऊर्जे दधातन। महेरणाय चक्षसे। जो वः शिवतमो रसस्तस्य भाजयते हनः। उशतीरिव मातरः। तस्मा अरङ्गमामओजसि अक्षयाय जिन्वथ। आपो जनयथा च नः। द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः। वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि। धृते दृग्गोहमामित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम्। मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे। धृते दृग्गुहमाज्योक्ते सन्दृशि जिव्यासं जोक्ते सन्दृशि जिव्यासं। नमस्ते हरसे शोचिखे नमस्ते अस्वरचिखे अन्यांस्ते अस्मत्तपन्तु हेतयः पावको अस्मद्भ्यग्गो शिवो भव। नमस्ते अस्तु विद्युते नमस्ते स्तन इन्दवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु। शान्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रिया न आप ओखदयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो स्मान् च भयं दिक्मः। तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगो शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात। अथ शान्तिसूक्तं सम्पूर्णः। अथ।